नमस्ते सत्ब्रह्मरूपे नमस्ते हरोपेन्द्रधात्रादिवन्दे नमस्ते प्रबन्नेष्टदानैगदक्षे, नमस्ते महालक्ष्मि कोलापुरेशी विधिकृत्तिवासा हरिर्विश्वमेतत् सृजत्यतिपादीदि यत्तत्प्रसिद्धं कृपालोकनादेवदेशक्तिरूपे नमस्ते महालक्ष्मि कोलापुरेशी त्वया मायया व्याप्तमेतत्समस्तं धृतं लीयसे देवि कुक्षौ हि विश्वं स्थितां बुद्धिरूपेण सर्वत्र जन्तौ नमस्ते महालक्ष्मि कोलापुरेशी यया भक्तवर्गा हि लक्ष्यन्तयेते त्वयात्र प्रकामं कृपा पूर्णदृष्ट्याम् अदो गीयसे देवि दे लक्ष्मी रिदित्वं। त्वं नमस्ते महालक्ष्मि कोलापुरेशी पुनर्वाक्पडुत्वादिहीनाहि मूका नरास्तैर्निकामं खलु प्रार्थ्यसेयत् निजेष्टाप्तये तेन मूकाम्बिका त्वं नमस्ते महालक्ष्मि कोलापुरेशी यदत्वैतरूपात् परब्रह्मणस्त्वं समुत् पुनर्विश्वलीलोद्यमस्ता तदा हुर्जनास्त्वां च गौरीं कुमारीं नमस्ते महालक्ष्मी कोलापुरेशी हरे जो हरेशादिदेहोद्धतेजोमयप्रस्फुरचक्रराजाख्यलिङ्गस्वरूपे महायोगिकौलर्षिहृत्पद्मगेः नमस्ते महालक्ष्मि कोलापुरेशी नमः शङ्कचक्राभयाभीष्टहस्ते नम त्र्यम्पके गौरिपद्मासनस्ते नमः स्वर्णवर्णप्रसन्ने शरण्ये नमस्ते महालक्ष्मि कोलापुरेशी इदं स्तोत्ररत्नं कृतं सर्वदेवैर्हृदि त्वां समाधाय य पडे नित्यमेष व्रजत्याशु लक्ष्मीं सविद्यां च सत्यं भवेत्तत्प्रसादात्